सहस्रारुद्रानुष्ठापिकः कौशिकी नमस्तेनात्तो लोके सुगीयते स्वाहा। ॐ तस्यां जगतां च कृष्णा भूताशाल पार्वती बालिकेश समाख्यात हिमाचल कृताश्रया स्वाहा। अन्ततं पिता परं रूपं ब्रह्माणि च मनोहरं दर्शनं चन्द्रोमुण्डं वृत्तेशं मनुष्ये स्वाहा। ताभ्यां सुमां चाख्यातीवासमनोहर ताभ्यास्ते श्रीमहाराजा भायस्त्रीमाचलं स्वाहा। नेषादिपचित्रो दृष्टं केनचिद्गुणः जानेवाङ्कपश्यतु देवी ललितां सुरेश्वरा स्वाहा। स्त्रीरतिमनुष्याभ्राशानां स्मन्त्रा सा तत्तिष्ठेन्द्रञ्जाभां दृष्टमास्ति स्वाहा। यान् रत्नानि मणयो भुजास्वाने प्रभुत्रैलोक्यसमस्तानि सम्भवं भान्ति ते गृहे स्वाहा। ऐरावतं समाने तु गजत्नं पुरन्दरा पुरुषानुभावं तथैभोच्ये सर्वाह्या स्वाहा। विमानं हसक्तं मे तुष्टं दैङ्गवेनः रत्नभूतमिहानितो यदायुष्योद्भुतं स्वाहा। महापद्मा समानितो।